प्रजैकमण्डलं समस्तपापकण्डनं स्वभक्तचित्तरञ्जनं सदैव नन्दनन्दनम् सुपिञ्चगुच्छमस्तकं सुनादवेणुहस्तकम् अनङ्गरङ्गसागरं नमामि कृष्णमादरम् मनोजगर्वमोचनं विशाललोललोचनं विधूतगोपलोचनं नमामि पद्मलोचनम् करारविन्दभूधरं स्मितावलोकसुन्दरं महेन्द्रमानधारणं नमामि कृष्णवारणम् कदम्बसूलकुण्डलं सञ्चारुगण्डमण्डलं प्रजाङ्गनैकवल्लभं नमामि कृष्णदुर्लभम् यशोरया समोदया सगोपया सरन्दयायुधं सुकैकदायकं नमामि गोपनायकम् तदैव पादपङ्कजं मदीयमानसे निजं ददानमुक्तमालकं नमामि नन्दबालकम् समस्तदोषशोषणं समस्तलोकपोषणं समस्तलोकमानसं नमामि नन्दलालसम् भुवरावतारकं भवानि कर्णधारकं यशोमती किशोरकं नमामि चित्तचोरकम् दृगान्तकान्तभङ्गिनं सदा सदालसङ्गिनं दिने दिने नवं नवं नमामि नन्दसम्भवम् गुणाकरं सुखाकरं कृपाकरं कृपापरं सुरद्विषन्निकन्दनं नमामि गोपनन्दनम् नवीनगोपनागरं नवीनकेलितत्परं नमामि मेघसुन्दरं ललितबालसत्पटम् समस्तदोषसुन्दरं नमस्तदोषशोषणं हृदम्बुजैकमोहनं नमामि कुञ्जमद्युगं प्रसन्नभानुशोभनम् निकामकामदायकं निकामकामदायकं मृगान्तचारुसायकं रसालवेणुगायकं नमामि कुञ्जनायकम् विदर्भगोपिकामनो मनोजकल्पशायिनं नमामि